वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती देवाय देवाजिनी देवते धीनामविद्योवतु श्री गुरुभ्यो नमः हरि ओम ततो दाहगर्दादीशाने ततो दाहगर्दादीशाने जानुमात्रं वितस्तिमात्रं वा जानुमात्रं वितस्तिमात्रं वा गरतं कृत्वा जलमापूर्य तत्रावकांशीपालं निक्षिपेत अस्मिन् कर्मणि प्रायः प्राचीनावीति आग्नेयभिमुखता दक्षिणापवर्गत्वं ततः कर्ता हस्तौ पादौ प्रक्षाल्य आचम्य अमन्त्रकं प्राणायामं कृत्वा देशकालौ संकीर्त्य अमुकगोत्रस्य अमुकशर्मणः पित्रादेः प्रेतस्य प्रेतत्वविमोक्षार्थं और्ध्वदेहिकं करिष्ये इति संकल्प्य प्राचीनावीति उपसरपेति संकुसुकः पितृमेधास्तृष्टुप भूमिप्रार्थने विनियोगः उपोसर्पमातरं भूमिमेता ऊरुव्यज संपृथिवीं सुषेवाम् ऊर्णं मृदायुवतिर्दक्षिणावता ईशा त्वा पातु निररुतेरुपस्थात् अपसरबन्धु ते प्रेता ये केचिदिह पूर्वजाः स्वस्य नः कृणुतामाशु अपातः पुनरागमतो इति भूमिं प्रार्थ्य दिविजाता अप्सुजाता या जाता औषधीभ्यः
वसुदेभ्यः अथो या अद्रिजा आपः अथो या अद्रिजा आपः अथो या अद्रिजा आपः अथो या अद्रिजा आपः तानस्तुन्धन्तु शुन्धनीः तानशुन्धन्तु शुन्धनीः तानशुन्धन्तु शुन्धनीः तानशुन्धन्तु शुन्धनीः इति स्थलशुद्धिं कृत्वा इति स्थलशुद्धिं कृत्वा स्थलशुद्धिं कृत्वा इति स्थलशुद्धिं कृत्वा अपेतेति यमः पितरस्तृष्टुप अपेतेति यमः पितरस्तृष्टुप अपेतेति यमः पितरस्तृष्टुप अपेतेति यमः पितरस्तृष्टुप भूमिप्रोक्षणे विनियोगः भूमिप्रोक्षणे विनियोगः भूमिप्रोक्षणे विनियोगः भूमिप्रोक्षणे विनियोगः अपेतवीतविचो सर्पताताः अपेतवीतविचो सर्पताताः अपेतवीतविचो सर्पताताः अपेतवीतविचो सर्पताताः अस्मा एतं पितरो लोकमक्रन् अस्मा एतं पितरो लोकमक्रन् अस्मा एतं पितरो लोकमकरन् अस्मा एतं पितरो लोकमकरन् अहो विरद्भिरक्तुभिर्व्यक्तम् अहो विरद्भिरक्तुभिर्व्यक्तम् अहो विरद्भिरक्तुभिर्व्यक्तम् अहो विरद्भिरक्तुभिर्व्यक्तम् यमो दोदात्यवसानोऽस्मै यमो दोदात्यवसानोऽस्मै यमो दोदात्यवसानमस्मै यमो दोदात्यवसानमस्मै मन्त्रेण इति मन्त्रेण इति मन्त्रेण पूर्वोक्तगर्तोदकेन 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 अन्यजलेन वा अन्यजलेन वा अन्यजलेन वा शमीशाखया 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 त्रिरप्रदक्षिणम् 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 परिव्रजन् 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 खातं प्रोक्षेद खातं प्रोक्षेद खातं प्रोक्षेत प्रतिपरिव्रजन मन्त्रावृत्तिः प्रतिपरिव्रजन मन्त्रावृत्तिः प्रतिपरिव्रजन मन्त्रावृत्तिः ततो वायव्याङ्घातान्तरे ततो वायव्याङ्घातान्तरे तद्बहिर्वा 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 त्रिकोणं स्थण्डिलं कृत्वा त्रिकोणं स्थण्डिलं कृत्वा त्रिकोणं कृत्वा उपलिप्योल्लिख्य उपलिप्योल्लिख्य अग्ने त्वं क्रव्यादनामासीति अग्ने त्वं क्रव्यादनामासीति औपासनाग्निं प्रतिष्ठापयेत् औपासनाग्निं प्रतिष्ठापयेत् कुशमूलेन खातमध्ये कुशमूलेन खातमध्ये यमाय दहनपतये चोल्लिखामि यमाय दहनपतये चोल्लिखामि इत्येकां रेखाम् उल्लिख्य इत्येकां रेखाम् उल्लिख्य कालाय दहनपतये चोल्लिखामि कालाय दहनपतये चोल्लिखामि इति उत्तरतः मृत्यवे दहनपतये चोल्लिखामि मृत्यवे दहनपतये चोल्लिखामि इति दक्षिणत उल्लिख्य तासु
तासुतिलोदकम् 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 निक्षिपेद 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 एभिरमन्त्रैः एभिरमन्त्रैः एभिर्मन्त्रैः एभिर्मन्त्रैः यमाय दहनपतये पितृभ्यः स्वधा नमः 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 इति मध्यरेखायाम् इति मध्यरेखायाम् कालाय दहनपतये पितृभ्यः स्वधा नमः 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 इति मध्यादुत्तरस्याम् मृत्यवे दहनपतये पितृभ्यः स्वधा नमः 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 इति मध्यादक्षिणस्याम् ततः खाते हिरण्यशकलानि तिलांश्च प्रक्षिप्य सजातीया हृदैर् यज्ञकाष्ठैश्च चितिं कुशलः कुर्यात् ततः कर्ता तस्यां बर्हिरास्तीर्य तदुपरि ऊर्ध्वलोम कृष्णाजिनमास्तीर्य प्रेतम् अग्ने उत्तरेण नीत्वा दक्षिणशिरस्कम् चितौ निवेशयेत् ततः प्रेतस्य मुखे नासिकाद्वये चक्षुर्द्वये श्रोत्रद्वये एवं सप्तच्छिद्रेषु हिरण्यशकलानि तदभावे आज्यबिन्दून् वा निक्षिप्य प्रेतशरीरे घृताक्तांस्तिलान् प्रक्षिप्य अतो देशकालौ संकीर्त्य प्रेतोपासनं करिष्ये इति संकल्प्य समिद्वयमादाय अग्निं कामम् लोकम् अनुमतिम् एताः प्रधानदेवताः अग्नावाज्येन प्रेतं प्रेतोरसि आज्येन
रसिरार्चेन प्रेतं प्रेतोरसिरार्चेन यक्ष्ये यक्ष्ये यक्षे यक्षे व्याहृतीनां परमेष्ठी व्याहृतीनां परमेष्ठी व्याहृतीनां परमेष्ठी व्याहृतीनां परमेष्ठी प्रजापतिः प्रजापतिरबृहति प्रजापतिः प्रजापतिरबृहति प्रजापतिर्बृहति प्रजापतिर्बृहति अनुवादानसमिद्धो मे विनियोगः अनुवादानसमिद्धो मे विनियोगः अनुवादानसमिद्धो मे विनियोगः अनुवादानसमिद्धो मे विनियोगः ॐ भूर्भुवस्व स्वाहा ॐ भूर्भुवस्व स्वाहा ॐ भूर्भुवस्व स्वाहा ॐ भूर्भुवस्व स्वाहा प्रजापतये नमः प्रजापतये नमः प्रजापतये नमः प्रजापतये नमः अग्निं परिसमुह्य अग्निं परिसमुह्य अग्निं परिसमुह्य अग्निं परिसमुह्य चित्तसहितमग्निं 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 परिस्तीर्य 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 दक्षिणतोऽग्नेः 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 पर्युक्ष पर्युक्ष परयुक्ष प्रोक्षणीं स्रुवं प्रोक्षणीं स्रुवं प्रोक्षणीं सर्वं चमसम् आज्यभाजनं च चमसम् आज्यभाजनं च चमसम् आज्यभाजनं च इति एकैकशः इति एकैकशः इति एकैकशः उत्तानानि पात्राण्यासादयेत् उत्तानानि पात्राण्यासादयेत् उत्तानानि पात्राण्यासादयेत् ततो गर्तोदकम् ततो गर्तोदकम् ततो गर्तोदकम् चमसे आसिच्य चमसे आसिच्य चमसे आसिच्य दर्भैः आच्छाद्य दर्भैराच्छाद्य दर्भैराच्छाद्य प्रणयेद प्रणयेद प्रणयेत इममग्न इदमनोऽग्निस्तृष्टुप इममग्न इदमनोऽग्निस्तृष्टुप चमसानुमन्त्रणे विनियोगः चमसानुमन्त्रणे विनियोगः इममग्ने चमसम्मा विजिह्वरः इममग्ने चमसम्मा विजिह्वरः प्रियो देवानामुत सौम्यानाम् प्रियो देवानामुत सौम्यानाम् प्रियो देवानाम् ईशयश्च मसो देवपानाः ईशयश्च मसो देवपानाः एषयश्च वसुदेवपानाः तस्मिन् देवा अमृता मादयन्ते तस्मिन् देवा अमृता मादयन्ते तस्मिन् देवा अमृता मादयन्ते इति चमसानुमन्त्रणं कृत्वा इति चमसानुमन्त्रणं कृत्वा प्रोक्षण्याङ्कुशैकरूपम् प्रोक्षण्याङ्कुशैकरूपम् पवित्रं निधाय पवित्रं निधाय जलमापूर्य जलमापूर्य गन्धादिक्षिप्त्वा गन्धादिक्षिप्त्वा अपस्त्रिरुत्पूय अपस्त्रिरुत्पूय पात्राणि सम्प्रोक्ष पात्राणि सम्प्रोक्ष अन्यदर्भेणाच्छाद्य अन्यदर्भेणाच्छाद्य पवित्रम् आज्यपात्रे निधाय तत्पवित्रम् आज्यपात्रे निधाय
तत्पवित्रमाज्यपात्रे निधाय आज्यपात्रं पुरतः संस्थाप्य आज्यपात्रं पुरतः संस्थाप्य आज्यपात्रं पुरतः संस्थाप्य आज्यपात्रं पुरतः संस्थाप्य आज्यमासिच्य तस्मिन् आज्यमासिच्य तस्मिन् आज्यमासिच्य स्वस्थाने निधाय स्वस्थाने निधाय स्वस्थाने निधाय ज्वलतादरभूलमुखेनावज्वल्य ज्वलतादरभूलमुखेनावज्वल्य अंगुष्ठपर्वमात्रं प्रक्षालितम् अंगुष्ठपर्वमात्रं प्रक्षालितम् अंगुष्ठपर्वमात्रं प्रक्षालितम् दर्भाग्रद्वयमाज्ये प्रक्षिप्य दर्भाग्रद्वयमाज्ये प्रक्षिप्य दर्भाग्रद्वयमाज्ये प्रक्षिप्य ज्वलता तेनैव दरभूल्मुखेन पुनर्ज्वलता तेनैव दरभूल्मुखेन आज्यन्त्रिः पर्यग्निकृत्वा आज्यन्त्रिः पर्यग्निकृत्वा तदुर्मुखं निरस्य तदुर्मुखं निरस्य अपस्पृष्ट्वा अपस्पृष्ट्वा तत्रस्थमेवाज्यम् तूष्णीमुत्पूय पवित्रमद्भिः प्रोक्ष्याग्नौ प्रहरेद आत्मनोग्रतो भूमिं प्रोक्ष तथा आत्मनोग्रतो भूमिं प्रोक्ष सर्वेषु आज्यं पवित्रं निधाय तत्र दर्वेषु आज्यपात्रं निधाय सर्वं दक्षिणहस्तेन गृहीत्वा सव्येन दर्भानादाय सहैवाग्नौ प्रताप्य दर्भाग्रैः स्रुवस्य बिलं पृष्ठं त्रिस्समृज्य मूलैर्मूलञ्च